स्वीकरणात् प्राक् दानं चिन्तयत सुरेखा सुदेश कामत। एकदा कश्चन मरुभूमौ मार्गभ्रष्टः जातः। तस्य समीपे यानि खाद्यवस्तूनि आसन् तानि दिनद्वये एव समाप्तानि। सः पिपासया जलं मृगयति स्म। घण्टाद्वयाभ्यन्तरे यदि जलं न लभ्येत तर्हि मम मरणं निश्चितमेव इति चिन्तयन् सः अग्रे गच्छन् आसीत्। तदा नातिदूरे कश्चन कुटीरः तस्य दृष्टिपथम् आगतः। पूर्वमपि मृगतृष्णां दृष्ट्वा भ्रान्तम् इत्यतः स्वनेत्रयोः विश्वासः तेन न कृतः। किन्तु सः कुटीरः तस्य अन्तिमम् आशास्थानम् आसीत्। सः स्वशक्तिं सङ्कलय्य कुटीरदिशि पादं न्यस्तवान्। यथा यथा सः कुटीरस्य समीपं गतवान् तथा तथा तस्य जीवनस्य आशा प्रवृद्धा। सः यथा कथञ्चित् कुटीरं प्राप्तवान्। कुटीरः तु निर्जनः आसीत्। जलस्य इच्छया सः कुटीरं प्राविशत्। कुटीरस्य अन्तः पश्यन् सः विस्मितः अभवत्। तेन तत्र एका कूपनलिका दृष्टा। अनुक्षणं तस्मिन् उत्साहः उत्पन्नः। सः वेगेन कूपनलिकायाः चालनम् आरब्धवान्। बहुधा प्रयत्ने कृते अपि जलं न प्राप्तम्। यतो हि कूपनलिका तु शुष्का आसीत्। हताशः सः इदानीं मरणमेव शरणमिति मत्वा तत्रैव अपतत्। तदा कुटीरस्य छद्मौ बद्धां जलेन पूर्णाम् एकां कूपीं सः दृष्टवान्। झटिति उत्थाय तां कूपीम् उद्घाट्य पातुम् उद्युक्तः। कूप्याः आवरणे एका चिटिका लग्रा आसीत्। चिटिकायां लिखितम् आसीत्, कूपनलिकायां कूप्याः जलं स्थाप्यताम्। तेन कूपनलिका जलं ददाति। जलस्य प्राप्तेः अनन्तरं पुनः जलेन पूरयित्वा कूपी अत्रैव स्थाप्यताम् इति। परिस्थितिः विचित्रा आसीत्। जलं पिबामि उत कूपनलिकायाः जलं स्वीकर्तुम् अस्य जलस्य उपयोगं करोमि इति तस्य मनसि प्रश्नः उद्भूतः। जलस्य स्थापनानन्तरमपि कूपनलिकातः जलं न प्राप्यते चेत् भूमेः अधः स्थितं जलमपि शुष्कं चेत् चिटिकायां लिखितं वाक्यं सत्यं न भवति चेत् इत्येवं सर्वं चिन्तयित्वा सः किंकर्तव्यता विमूढः जातः। किञ्चित् विचार्य कम्पमानः सः कूपनलिकायां जलपूरणम् आरब्धवान्। तदनन्तरं देवं सम्प्रार्थ्य कूपनलिकां चालयितुम् आरभत। आश्चर्यं नाम अचिरात् एव कूपनलिकातः शीतलजलप्रवाहः आरब्धः। तत् जलं तु अमृततुल्यम् आसीत्। सः आकण्ठं जलं पीतवान्। किञ्चिदनन्तरं सः कूपीं जलेन पूरयित्वा स्वस्थाने अस्थापयत्। तदानीं काचस्य काचित् कूपी तेन दृष्टा। जिज्ञासाकारणात् सः तां कूपीम् उद्घाट्य अपश्यत्। तस्यां कूप्यां मरुभूमेः मानचित्रम् आसीत्। मरुभूमेः बहिः गन्तुं मार्गः तत्र रेखया निर्दिष्टः आसीत्। सः तत् मानचित्रं सम्यक् मनसि धृतवान्। समीपे एव बह्व्यः कूप्यः आसन्। सः एकस्यां कूप्यां जलं पूरयित्वा कुटीरात् बहिः आगतवान्। किञ्चिद्दूरं चलित्वा किमपि विचिन्त्य सः पुनः कुटीरस्य अन्तः अगच्छत्। छदौ स्थापितायाः कूप्याः चिटिकायां सः लिखितवान्, विश्वसित
एषा कूपनलिका जलं ददाति। बहिः गच्छन् सः अचिन्तयत्, परिस्थितिः नितरां कठिना स्यात् चेदपि प्राप्त्याः आशा न त्यक्तव्या। प्राप्तेः पूर्वं दानमपि करणीयम्। अस्माकं योगदानं स्वीकरणात् अपि अधिकं स्यात् इति।